یہِ مہراز چھُ وۄنۍ شنکر ساکار آرام کرُن۔ امہِ خٲطرٕ یُس سامگری چھِ تھٲومٕژ اَسہِ أنِتھ ہون سامگری منٛز، تتھ منٛز چھُ نابد تھوٚمُت اَسہِ أنِتھ، ناباد کرسٹل لایا ہے، ریڈ چندن پوڈر لایا ہے، وائٹ چندن پوڈر لایا ہے، لونگ لایا ہے، الائچی چھوٹی لائی ہے، دالچینی ثابوت لایا ہے، شاہ گلوئی لایا ہے، بھوت جٹا لایا ہے، گوگل دھوپ لایا ہے، کوپھور لایا ہے، مچر کنڈ لایا ہے، دوتوریا کا بیج لایا ہے، کالا مرچ لایا ہے، لٹ مرچ لایا ہے۔ یہ 14 چیزیں اس میں سامگری میں ہونی चाहिए शंकर साकार में۔ सबसे ज़्यादा ये पॉइजनस ड्रग्स हैं, सिर्फ इसको नीलकंठ की वजह से इसमें मिश्रित रखी हुई है साथ, जिससे ये हमारे महादेव इसको ग्रहण करता है और ये हमको अनुग्रह करेगा। इसी दौरान हमने आरंभ करना पड़ेगा अब शिव सहस्त्रनाम साकार, उसकी पूजा विधि। उठाओ हाथ में फूल पुष्प हाथ में रखो। ओम संभवन्ति न भवन्ति यथा पुनः सर्वे भूता भूतस्य हरिस्मितम् तेजसाष्टोचर सहस्रनुवांसत्रस्मेष्टनो यश्रुत्वा मुनिजनश्रेष्ठा सर्वान् कामान् अवेशते। कर तो महाराज मी तो पाहन वह असे श्री शिव सहस्रनामा सूत्रा जैसे तुंडा ऋषा अनुष्ठा छंदा श्री शिव परमात्म देवता आत्म पार कोई पार निवार्थम पाप निवार्थम शिव प्रेरणार्थम ओम ए वेन योग पुनः देवी श्रवणा पुनः देव मारा पांचला वेना ती यजमसला वेना ब्यासला वेना करे मारा कार्य आसना। ओम ओगुष्भ्याम नमः, न तर्भ्याम नमः, म मदिभ्याम नमः, श शिखा अनमिकाम नमः, वा कनिष्काम नमः, य करतले पुष्भ्याम नमः। करो आंगन्यासन। ओम नमः शिवाय मंत्र। ओम हृदयाय नमः, न शीर्षे स्वाहा, मा शिखाय वष्ट, श कवचाय होम, वा नेत्राय वष्ट, य अस्त्राय फट। करियो मारा प्राणायाम हन, करियो ध्यान भगवती महादेव सुन। देवं सदा कलशोमकरम त्रिनेत्र पद्मासनं सुवरदाभ्यदम त्रिशोभम शुभाम्बया भुजवरम भुष्ट्याच देवा वामे कितं शमन वै गहरम नमः मे। त्रय मरा आहुति वही। ओम तत्पुरुषाय वेदमय स्वाहा, महादेवाय धीमहि स्वाहा, तन्नो शिव प्रचोदयात् स्वाहा। तत्पुरुषाय वेदमय महादेवाय धीमहि स्वाहा, तन्नो शिव प्रचोदयात् स्वाहा। तत्पुरुषाय वेदमय महादेवाय धीमहि तन्नो शिव प्रचोदयात् स्वाहा। तुले मरा पोचबर्गन आजक्या शिवस्तुतीची कारीन। आदिनाम देव्यं व्याधिनां मूलक्रन्त्रेण उपद्रवानं दलन महादेव मा उपास्महे। हम पापी पाप किपन निपुणा शंकर भवान, अहं भीतो भीता वै वितरणे ते व्यसन्यता, अहं दीनो दीनो धरन विद समजत मित्रत, न जाने हम वक्त्रम कर सकल शोचे मयि कृपा, जनस्तत्पादाव श्रवण मनन ध्यान निपुणा, स्वयं ते तीर्ण न खलु करुणा ते सुकरुणा, भवे लीने दीने मयि मनन हीने न करुणा, कथम नाथ ख्याता तमस कर ना सागरिते। यम परिचित ध्यान श्लोक अमनी त्रनवनी ध्यान श्लोकन बूझतो अमुक अर्थन क्या वनान, यमिस न तारीख संस्कृत फिक्री सह हेकि हिंदी मज बूझित। أدین ہُنٛد یُس اوشدِ چھُ آسوُن، ویدین ہُنٛد یُس موٗل گالان، کٹھِنٮ۪ن وۄپدرون درٛوت یُس چھُ وایان، تس مہادیوس کر پوٗزا، أمِس مہادیوس، أمِس ہا شِو شنکرس، أمِس آشتوشس کر بہٕ پوٗزا۔ ہی شنکر چھُس بہٕ پٲپی آسوُن، ژٕ یاپا پانہٕ چھُکھ ناشہِ کران، کھوٗژمُت چھُس بیٚیہِ خوف چھُ مےٚ باسان، ژٕ یا بَے دِوان ژٕے بایِک آسان، چھُس بہٕ دیٖن بیٚیہِ ٲدین ہُنٛد ٲرُتھ، ٲرتٮ۪ن بوسر چھُکھ تاران، کر دیا مےٚ بۄدِ ہیٖنَس پٮ۪ٹھ ژٕ پانے، اَمہِ کھۄتہٕ زیادٕ چھُس نہٕ کینٛہہ تہِ زانان۔ ہی شنکر چٲنۍ ژرنہٕ کملن ہُنٛد یُس کرِ شرٛوَن بیٚیہِ نِدیاسن، تریا پانے سُہ بوساگرس حاجت، چانہِ کٹاکھٮ۪ن ہُنٛد کتہِ روزان، سمسارس منٛز پھٕٹمٕتِس مےٚ دۄکیس وِژھار روٚست مےٚ یِس وۄنۍ ناتھس۔ ییٚلہِ کرکھ نہٕ دیا مےٚ موٗڈ باوٕ سوٗنٛچتِس، ناو چھُن دیا ساگر وَنہٕ بہٕ کس، کتہِ سپدِ ناو چون مشہوٗر زگتس، سداشو چھُ تاران بوساگرس، مہادیو چھُ تاران، شِو شنکر چھُ تاران، ستگور چھُ تاران بوساگرس۔ وۄنۍ مہراج چھُ میمنا پہرٕکۍ 33 شلوٗکن پرٕنۍ پرٛٮ۪تھ کُنہِ ہتس سۭتۍ۔ پٔرتو مہراج 3 شلوٗکن گۄڈنِکۍ۔ ॐ श्री पुष्पदन्तवाच मम्नापारन्त परमगदिशो यस्य सदृशे सुते ब्रह्मादीना अपि तद्वसना त्वयि गिरा अथा वाचा सर्वा समधि परिणाम वदिगण मम तेष सोत्रे हरिनिरपवादा परिकर अतीतापन्थानां तव च महिमा वाग्मनसयोर् अतस्व्याख्यां चिकितमभिधत्ते शतुरपे स्वकस्य स्तोतैम्या कतिविद्गुणा कशिवशिया पदे तुर्वाचीने पद्यतन्मना कशिनौचा मधुस्फीता वाचा परम अमृत मत तवै प्रेमं किं वा अपि स्वर्गुरो मे पदं मम ते तावानि गुणकथन पुण्येन भवता पुनामी तस्मै पुरमथन मदे व्यवसता। तुले मरावा आवती असं न। ॐ चित्रायै स्वाहा, स्थानै स्वाहा, प्रभुवे स्वाहा, भानुवे स्वाहा, प्रभुवाय स्वाहा, वरदाय स्वाहा, वराय स्वाहा, सर्वतमेने स्वाहा, सर्वविख्याताय स्वाहा, सर्वमन्ये स्वाहा, सर्वकरोदयाय स्वाहा, जटिने स्वाहा, चमने स्वाहा, शिखिखण्डने स्वाहा, सर्वांग्ने स्वाहा, सर्वभावनाय स्वाहा, हराय स्वाहा, हरणाख्याय स्वाहा, सर्वभूतहराय स्वाहा, विभुवे स्वाहा, प्रभुवते स्वाहा, निपुणवते स्वाहा, नेताय स्वाहा, शाश्वताय स्वाहा, द्रवाय स्वाहा, श्मशानशाने स्वाहा, भगवते स्वाहा, खचराय स्वाहा, गोचराजवाय स्वाहा, अभिवादाय स्वाहा, मा करणे स्वाहा, तपस्विने स्वाहा, भूतभावनाय स्वाहा, उमंतवेश प्रशिक्षणाय स्वाहा, सर्वलोक पितामहाय स्वाहा, मा रूपाय स्वाहा, मा कायाय स्वाहा, विश्वरूपाय स्वाहा, मा यश्य स्वाहा, महामन्ये स्वाहा, सर्वभूतामन्ये स्वाहा, विष्णुरूपाय स्वाहा, मा हन्वे स्वाहा, लोकपालाय स्वाहा, अनतिष्ठात्मन्ये स्वाहा, प्रसादाय स्वाहा, हरिणगर्भमये स्वाहा, पवित्राय स्वाहा, मैत्य स्वाहा, निमाय स्वाहा, निम्याश्रयाय स्वाहा, सर्वकर्णे स्वाहा, सुमाभूताय स्वाहा, आदिय स्वाहा, अधिकाराय स्वाहा, निधिय स्वाहा, सहस्रख्याय स्वाहा, विशालखाय स्वाहा, सोमाय स्वाहा, नक्षत्र साधकाय स्वाहा, चंद्राय स्वाहा, सूर्याय स्वाहा, शनिय स्वाहा, केतवे स्वाहा, ग्रहाय स्वाहा, गृहपत्ये स्वाहा, वराय स्वाहा, अनियंत्रे स्वाहा, अनानमस्कृत्य स्वाहा, मृगबाना परोनाय स्वाहा, अनदाय स्वाहा, मा तपसे स्वाहा, गुर तपसे स्वाहा, आदिनाय स्वाहा, दिना साधनकाय स्वाहा, सुमंत सारकाय स्वाहा, मंत्रने स्वाहा, परमानाय स्वाहा, परम तपसे स्वाहा, योगिने स्वाहा, याजाय स्वाहा, मा बीजाय स्वाहा, मा रत में स्वाहा, महाबलाय स्वाहा, सुवर्णवरत्से स्वाहा, सर्वज्ञाने स्वाहा, सुबीजाय स्वाहा, बीजवाहनाय स्वाहा, दशवाहने स्वाहा, अनिमिषाय स्वाहा, नीलकंठाय स्वाहा, उमापत्य स्वाहा, विष्णुरूपाय स्वाहा, स्वयं श्रेष्ठाय स्वाहा, बलवीराय स्वाहा, अबलाय स्वाहा, गणाय स्वाहा, गणकर्णे स्वाहा, गणपते स्वाहा, ओ भगवासे स्वाहा। तुले तिजुसे इथे पचपन साकारं तुल तिजुसे शुक्लो मजे जूत्र मजे नामासे यो रुद्र अग्नो यो अस्तो यो अशोधीशो यो वनस्पतेशो यो रुद्र विश्वा धनो विश्व तमसे रुद्राय नमो अस्तु देवा। ओम कामाय स्वाहा। तुली बे पोषण बाबा। तव श्रियं यत् जगतुदैरैक्य प्रलयक्रत्रये व्यस्तो व्यस्तं त्रिषु गुणविनाशतनुषो अभयानाम् अस्मिन् वरद रमणीयामरमणि व्यन्त्यं व्याक्रोशे विदधति हे के जडिदिया किमिहा किं काया सुकल किं पाया त्रिभुवनं किमाधारो दाता सुजति किं पादान इति च। अतः केशरिये तं यनवसरदस्तो यत् दिया कुकर कोयम काचे मुकर यति मोहाय जगताम अजन्मानो लोका किम वै वसंतो जगताम अधिष्ठातारं किं बहुविदरनादेति बहुते अनीशो वा कुर्यात् भवन जनने का परिकरो यतो पुमरवर्षं शहरती में। तुले मारा वही आहुत्य। ओम मंत्र ओम मंत्र वेदे स्वाहा, परमाय स्वाहा, मंत्राय स्वाहा, सर्वावकराय स्वाहा, हराय स्वाहा, मंडल धाराय स्वाहा, धन वे स्वाहा, वानहस्ताय स्वाहा, कमलम्बे स्वाहा, अश्विने स्वाहा, शतनिधे स्वाहा, खड्गिने स्वाहा, पटदमस्ते स्वाहा, आयर धन्ये स्वाहा, भूते स्वाहा, सूत्रे हस्ताय स्वाहा, स्वरूपाय स्वाहा, तेजसे स्वाहा, तेजस्कराय स्वाहा, नित्य स्वाहा, उदिश उन्निशेषण्ये स्वाहा, सुविकताय स्वाहा, उदग्राय स्वाहा, विनताय स्वाहा, वीरदाय स्वाहा, हरिनेत्राय स्वाहा, सुदीक्षणाय स्वाहा, कृष्णाय स्वाहा, सुगाल रूपाय स्वाहा, सिद्धार्थे स्वाहा, मृणाय स्वाहा, सरशुभकाराय स्वाहा, अजाय स्वाहा, बोरूपाय स्वाहा, ओम गंधधारायण्य स्वाहा, कपदिन्य स्वाहा, उर्वशीरत्से स्वाहा, उर्वशीलिंगाय स्वाहा, उर्वशान्य स्वाहा, नभस्थलाय स्वाहा, त्रिजटने स्वाहा, चीरवासने वाससे स्वाहा, रुद्राय स्वाहा, सेनापत्ये स्वाहा, खगाय स्वाहा, अहचराय स्वाहा, नक्तचाराय स्वाहा, नितमन्वे स्वाहा, सर्वोच्च साय स्वाहा, गजिने स्वाहा, दित्तिने स्वाहा, कालाय स्वाहा, लोकदात्रे स्वाहा, गुणाकराय स्वाहा, सिंहशा दुर्रूपाय स्वाहा, दूरशर्मा भरतमूर्ताय स्वाहा, कालयोगिने स्वाहा, मानाधाय स्वाहा, सर्वकामाय स्वाहा, क्षुद्रा पथाय स्वाहा, ओम निशाचराय स्वाहा, प्रेतचारणे स्वाहा, भूतचारणे स्वाहा, महेश्वराय स्वाहा, बहुरूपाय स्वाहा, बहोदराय स्वाहा, सुवर्णवन्ये स्वाहा, अमिताय स्वाहा, गत्य स्वाहा, मृत्युप्रियाय स्वाहा, मृत्यु तप्ताय स्वाहा, नेत्रकाय स्वाहा, सर्वलोकास्काय स्वाहा, ओम घोराय स्वाहा, तपसे स्वाहा, पाशाय स्वाहा, नित्याय स्वाहा, गिरिरोहाय स्वाहा, नभसे स्वाहा, सहस्रस्ताय स्वाहा, विजयाय स्वाहा, व्यवसाय स्वाहा, अति निद्राताय स्वाहा, अमर शरणाय स्वाहा, धर्म नामन्ये स्वाहा, यज्ञिने स्वाहा, कामनाशकाय स्वाहा, दखि यज्ञ पहारण्ये स्वाहा, सुवर्णाय स्वाहा, मध्याय स्वाहा, तेजु पहारण्ये स्वाहा, बलिने स्वाहा, मदिताय स्वाहा, अष्टाय स्वाहा, अष्टाय स्वाहा, ओम औराय स्वाहा, ओम गंभीर रोधो शाय स्वाहा, ओम गंभीराय स्वाहा, ओम गंभीर भल वाहनाय स्वाहा, ओम निग्रोध रूपाय स्वाहा। तिरुस शुक्लमसे सूत्रमसे दामासे प्रयो देवतानं देवता विघ्ननामि यो रुद्रा। अग्नो यो अस्तु यो औषेद्यो यो वनस्पतेशो यो रुद्रा विश्वा भवन्तो विश्वे तस्मै रुद्रानुमो अस्तु देवा। ओम नैग्रोधाय स्वाहा। ओम त्रिसाख्यं योगा पशुपतिवशवनमिते प्रबन्ये प्रस्थाने परम् इदम् इदापथ्यमिति च रुचिना वैक्रा कुटनलाना पथयुषां निनामेको गम्यं तमसि पयसाम नव इव मोह्या खट्वाङ्ग परशर्जिनं भस्म फणिना कपालं चेति यत् तव वरद तन्त्रोपकरणं सुरा त्वं तां हृदे ददतन भवतो प्रणहितां नहि स्वात्मा राम विषय मृगतृष्णा ब्रह्मीते द्रवं च सर्वं सकलम् अपरस्तो द्रवमिदं परो दैव्या त्रैवे जगति गदिते व्यस्तिविषये समस्तेभ्य तस्मिन् पुरमथन तैवे मतैव सुत्वं मे तां न खुल नुन दृष्टा मुखरता त्रयमरम आहुति हैं। वृक्ष कर्ण सिते तैहि स्वाहा शुभ स्वाहा सती क्षण दक्षिणाय स्वाहा महाकायाय स्वाहा मान्याय स्वाहा विष्णु केशनाय स्वाहा हरिय स्वाहा यज्ञ स्वाहा सुयोगा पीड़वाहनाय स्वाहा तीक्षण तपसे स्वाहा हर्षाय स्वाहा सहायाय स्वाहा कर्मकाल विद्या स्वाहा विष्णु प्रसादिताय स्वाहा यज्ञ स्वाहा सुमिद्राय स्वाहा वडवा मुखाय स्वाहा हताशन सहाय स्वाहा प्रशांत मन्य स्वाहा हताशनाय स्वाहा उग्र तेजसे स्वाहा महातेजसे स्वाहा जया जय स्वाहा विजय स्वाहा काली विद्या स्वाहा ज्योतिषामया नाय स्वाहा सिद्धिय स्वाहा सर्व विग्रहाय स्वाहा शिखन्य स्वाहा मंडन्य स्वाहा जटिन्य स्वाहा ज्वालन्य स्वाहा मूर्तिजाय स्वाहा दुर्लभालाय स्वाहा बलिन्य स्वाहा वैन्य विनय स्वाहा पन विनय स्वाहा तालिन्य स्वाहा खलिन्य स्वाहा काला कंटकटाय स्वाहा नक्षत्र विग्रह मत्य स्वाहा गुण विरुद्धलयाय स्वाहा अग्माय स्वाहा प्रजापत्य स्वाहा विश्वबाहव्य स्वाहा विभागाय स्वाहा सर्वतोमुखाय स्वाहा ओम विमोचनाय स्वाहा सर्वगणाय स्वाहा ओम हरण कवचो द्वाय स्वाहा मेणजाय स्वाहा बलचारणे स्वाहा महिचारणे स्वाहा सुताय स्वाहा सर्वतूर्ण निवादिने स्वाहा सर्वतोद परिग्रहाय स्वाहा वयाल रूपाय स्वाहा गोवासने स्वाहा हंसमालिने स्वाहा तर गंग विद्ये स्वाहा त्रिदशाय स्वाहा त्रिपदि भूमे स्वाहा सर्वबंध विमोचनाय स्वाहा असुरे दृणाबंध बंधनाय स्वाहा यदिश विनाशाय स्वाहा सांख्या प्रसादाय स्वाहा द्रवासिसे स्वाहा सर्वसाधुनि सेविताय स्वाहा प्रसिद्ध कदनाय स्वाहा विभागाय स्वाहा अतुलाय स्वाहा यज्ञभाविद्ये स्वाहा सर्ववासाय स्वाहा सर्वचारिणे स्वाहा सुवासिसे स्वाहा वासुभोपामाय स्वाहा हेमाय स्वाहा हेमकराय स्वाहा अज्ञाय स्वाहा सर्वधारिणे स्वाहा दुरोत्तमाय स्वाहा लोहिताख्याय स्वाहा महाख्याय स्वाहा विजाख्याय स्वाहा विशारदाय स्वाहा संघाय स्वाहा विग्रहाय स्वाहा करत्रे स्वाहा मृगचर्म निवासनाय स्वाहा मुखाय स्वाहा मुखदेहाय स्वाहा कालनीय स्वाहा सर्वकामधाय स्वाहा सर्वकाम प्रसादाय स्वाहा सुबलाय स्वाहा बलरूप विषय स्वाहा सर्वकामवराय स्वाहा। वरदाय स्वाहा। ओम सर्वतोमुखाय स्वाहा। तुले मराठी दिवसे दिवसे शुक्लमसे सूत्रमसे दामासे प्रियो देवतानां देवता विज्ञानामि। ओम यो रुद्रा अग्न्यो यो अप्सो यो अशुद्धीशो यो वनस्पतेशो यो रुद्रो विश्वा भवने विशेष तस्मै रुद्राय नमो अस्तु देवा। ओम आकाश निर्वारोपाय स्वाहा। तुलिबे पोषण तव श्रिया यद परिविरह हरिरदा परेचेतं यातावनलम अबधस्ते वपुषा ततो भक्ते श्रद्धा वर गुर गुणाभ्या गिरिष्यत् स्वयं तस्ते ताभ्यां तव किं निवर्तेन फलते अयत्नादा साधय त्रिभुवन वरैव व्यतिकरं दशासोयत् बाहो अमृतरन कुण्डो परवशा शिरा पद्मा श्रेणी रुचति चरणाभो रोहबले चित्रायास्तम्भ तैते त्रिपुरहर भस्पोजतमिदम् अमोष्मे ते सेवा समधिगत सारम भुजवन बलात् कैलासे पे तदतिवसतो वे क्रमयताम अलम्ब्या पाताले फलशिथिलितां शिरसे प्रतिष्ठातम् आसीद्रवम् उपचितो मोयति खला। तुले मराहोती निपातिने स्वाहा, औषाये स्वाहा, कुपवे स्वाहा, रुद्रोपाये स्वाहा, अंशुभे स्वाहा, आत्ताये स्वाहा, पोरुष्मे स्वाहा, सर्वचसिने स्वाहा, वसुगाये स्वाहा, महावेघाये स्वाहा, मनोवेघाये स्वाहा, निशाचराये स्वाहा, सर्ववासिने स्वाहा, श्रियोवासिने स्वाहा, उदेशकराये स्वाहा, हरिये स्वाहा, मुनिये स्वाहा, आत्मने स्वाहा, निरोलोकाये स्वाहा, सुभागाये स्वाहा, सहस्रधाये स्वाहा, पक्षिणे स्वाहा, पक्षिरूपाये स्वाहा, अतिदीप्ताये स्वाहा, विषापत्ये स्वाहा, उमादाये स्वाहा, मदनाये स्वाहा, कामाये स्वाहा, विषावताये स्वाहा, अर्थकाराये स्वाहा, यक्षसे स्वाहा, वामदेवाये स्वाहा, वामाये स्वाहा, प्रागदीक्षणाये स्वाहा, वामनाये स्वाहा, सिद्धयोगिने स्वाहा, महेश्वर्ये स्वाहा, सिद्धार्थाय स्वाहा, सिद्ध साधकाय स्वाहा, व्यक्तिवे स्वाहा, व्यक्तिरूपाय स्वाहा, विपनाय स्वाहा, मूर्धवे स्वाहा, अकियाय स्वाहा, महासेनाय स्वाहा, विशाखाय स्वाहा, पुष्टभागाय स्वाहा, गवापतये स्वाहा, वृजस्ताय स्वाहा, प्रतिस्वभवेने स्वाहा, सुंदरभावनाय स्वाहा, गीतनिप्रकराय स्वाहा, तालाय स्वाहा, महादेवे स्वाहा, मुदो कलो चराय स्वाहा, वाच पतस्थाय स्वाहा, वाचसनाय स्वाहा, नित्यश्राम पूजिताय स्वाहा, ब्रह्मचारिणे स्वाहा, लोकाचारणे स्वाहा, सर्वचारणे स्वाहा, विचार वेधे स्वाहा, विषानाये स्वाहा, ईश्वराय स्वाहा, कालाय स्वाहा, निशाचारणे स्वाहा, पिनाकृदिश्ये स्वाहा, निमित्तस्थाय स्वाहा, निमित्ताय स्वाहा, शंभवे स्वाहा, नंदकराय स्वाहा, हरिय स्वाहा, ओम नंद शिराय स्वाहा, नंदिने स्वाहा, ओम नंदाय स्वाहा, ओम नंदवर्धनाय स्वाहा, ओम भगहारणे स्वाहा, ओम निहत्रे स्वाहा, ओम कालाय स्वाहा, ओम ब्रह्मविदावराय स्वाहा, ओम चित्राख्याय स्वाहा, ओम महालिंगाय स्वाहा, ओम चारुलिंगाय स्वाहा, ओम लिंगाध्यक्षाय स्वाहा, ओम सुराध्यक्षाय स्वाहा, ओम लोकदक्षिणाय स्वाहा, युगावाहये स्वाहा, बीजदक्षाय स्वाहा, बीजकृत्य स्वाहा, अभित आत्मा गत्य स्वाहा, बल्लाय स्वाहा, इतिहासकाराय स्वाहा, कल्पाय स्वाहा, गोतमाय स्वाहा, निशाकराय स्वाहा, दब्बभाय स्वाहा, आदिभाय स्वाहा, वेदभाय स्वाहा, ओम वश्याय स्वाहा। तिजुसे शुक्लमसे सूत्रमसे धामासे प्रयो देवता देवताभ्यो गृह्णामि। ओम यो रुद्रा अग्नो यो अप्सो यो अशुद्धीशो यो वनस्पतिशो यो रुद्र। विश्वा बामुनः विशेष तस्मै रुद्राय नमो अस्तु देवा। ॐ वैश्वकराय स्वाहा। यत्रेन्द्र सूत्रानो वरद परमोचैरभिसति मदो चक्रे बाणा परिजन विधेय त्रिभुवना न तचक्रं तस्मिन् चरणयो न कसतो नेते भवति शरसायोर्भुवते अखाण्ड ब्रह्माण्ड किं च किति देवासुरकृपा विधेयस्यासीन्द्रन् विषं संहतवता सकलमाशा कण्ठे तव न कुरुतेन श्रेयमुहुः विकारोऽपि श्लादो भवन भयभङ्ग व्यसनिना असीद्यार्थानैव कजतपि सदैव सुरनरै निवर्तन्ते नित्यं जगति जयनो ये शिवशिखा सपश्यन्ये शेतामितुरसुरसाधारणमभूत् सुभ्रासुमृतैव्यात्मा नैव विशेषपैथ परिभव। तुलिमरा आहुति कलिय स्वाहा, लोकृते स्वाहा, पुष्पते स्वाहा, महाकृते स्वाहा, अनुषाय अनुषपदाय स्वाहा, परमात्मा अखिलमूर्ते स्वाहा, बलवते स्वाहा, शुक्राय स्वाहा, नीतिये स्वाहा, नीते स्वाहा, सुधापन्ये मन्ये स्वाहा, सुधामानाय स्वाहा, मनोगते स्वाहा, भो प्रसादाय स्वाहा, सुप्रभाग्नाय स्वाहा, धर्मनाराय स्वाहा, अभिनेत्रिजिते स्वाहा, वेदकराय स्वाहा, मंत्रकराय स्वाहा, विशूचे स्वाहा, सुमरमर्दनाय स्वाहा, महोमेध निवासिने स्वाहा, महोधाराय स्वाहा, विषकराय स्वाहा, अग्निज्वालने स्वाहा, महाज्वालने स्वाहा, इति गुम्राय स्वाहा, हुताय स्वाहा, हविष्ये स्वाहा, विष्णाय स्वाहा, शंकराय स्वाहा, नित्यवर्च सिद्धिवे स्वाहा, धूम्रकेतनाय स्वाहा, आय स्वाहा, सर्वसौलब्धाय स्वाहा, शोभनाय स्वाहा, निर्वाग्राय स्वाहा, सुमस्ताय स्वाहा, सवितभोगाय स्वाहा, भग्न्याय स्वाहा, ओम भागकराय स्वाहा, लघुवे स्वाहा, उत्संगाय स्वाहा, महागंगाय स्वाहा, महागर्भपरायणाय स्वाहा, कृष्णवर्णे स्वाहा, सुर्वनाय स्वाहा, सर्वदेनामिद्राय स्वाहा, महाबाधाय स्वाहा, महाहस्ताय स्वाहा, महाकायाय स्वाहा, महायशिषे स्वाहा, महाभूर्ते स्वाहा, महामात्राय स्वाहा, महानेत्राय स्वाहा, महालयाय स्वाहा, महादंताय स्वाहा, महाकर्णाय स्वाहा, महामूढ़ाय स्वाहा, महाहनवे स्वाहा, महासेनाय स्वाहा, महाकुंभवे स्वाहा, महागीर्वाय स्वाहा, शमशान नित्य स्वाहा, महावृक्षे स्वाहा, महोरस्काय स्वाहा, अंतारमन्ये स्वाहा, मृगलयाय स्वाहा, महाकोटिये स्वाहा, महातकाय स्वाहा, महोगृष्टाय स्वाहा, महानहसाय स्वाहा, लब्नाय स्वाहा, लब्धोष्टाय स्वाहा, महामायाय स्वाहा, पयोनिधिये स्वाहा, महागंगाय स्वाहा, महादुष्टाय स्वाहा, महाजहाय स्वाहा, महामुखाय स्वाहा, महानखाय स्वाहा, महारोमिने स्वाहा, महाकेशाय स्वाहा, महाजटाय स्वाहा, उत्पातलाय स्वाहा, प्रसादाय स्वाहा, प्रत्याय स्वाहा, गिरे प्रसादनाय स्वाहा, स्नेहाय स्वाहा, अग्निहस्तनाय स्वाहा, अजिताय स्वाहा, महामुनिये स्वाहा, वृक्षकाराय स्वाहा, ॐ वृक्षिहितवे स्वाहा, अलनाय स्वाहा, अनुलाय स्वाहा, वायुवाहनाय स्वाहा, मृण्डलिने स्वाहा, मरोदमने स्वाहा, ॐ वेद वेद वेदागंग दर्पण्यै स्वाहा। तीसुसे शुक्लमसे सूत्रमसे धामासे प्रेव देवतानं देवतेभ्यो गृह्णामि। ॐ यो रुद्रा अग्नो यो अस्तो वो औषधीषु यो वनस्पतिषु यो रुद्रा विषा भवना विशेष तस्मै रुद्राय नमो अस्तुस्तेव। ॐ अर्थवर शरणानये स्वाहा। Today हमारा पोषण। महीपादा दातात् व्रजति स साशंशयं पदं पदं विष्णु ब्रह्मा भुज परिधरो न गृहगणं मोद्रौय समयायन वृत जटाता डिटतटा जगत रक्षा एतं नटसिनुन् वामे विभूता विवे व्यापी तारा गुण गुणति फेनो गुण रचे प्रवाहो वा राम्या पशुतल तु दृष्टा सरस्वती जगदीपा कारं जलदिवल यं तेन कृतिमे तनेनैवो नेयं धृतमयं देवं तव वपो रथाख्योनि यन्ता शतदत्त रघेन्द्रो धनरथो रथांगे चंद्राको रथ चरण पाने शरीते विदेश घोषते कोयं त्रिपुरम धनम आडर बर विदे विधेये कृणन्तो न खल पर तंत्र प्रबुधं प्रन्तुस्मादेव प्रपरस्मशेव वारे महामृहेत्यो रत्नजयेनुमुस्तत्यों समासतायै स्वाहा। सहस्रमेकाख्यात्नायै स्वाहा। युजापादभुजायै स्वाहा। गुहायै स्वाहा। प्रकाशय स्वाहा। गजामायै स्वाहा। उमुदाधारायै स्वाहा। अभिगंभायै स्वाहा। सुप्रदर्शनायै स्वाहा। अपारप्रियायै स्वाहा। सर्वकर्ण कनकायै स्वाहा। कंचन क्षेव्ये स्वाहा। नंदिने स्वाहा। नंदकराय स्वाहा। ओम भवाय स्वाहा। पुष्करस्थाय स्वाहा। विश्वसत्राय स्वाहा। द्वापत्रास्नाय स्वाहा। आधाय स्वाहा। यज्ञाय स्वाहा। यज्ञसमाहिताय स्वाहा। नखितचराय स्वाहा। कालाय स्वाहा। मकराय स्वाहा। कालपूजिताय स्वाहा। सुगुणाय स्वाहा। गणकार्य स्वाहा। भूतवाहन सारश्रिय स्वाहा। भस्मशाह विनय स्वाहा। भस्मयोगिने स्वाहा। भस्मरूपाय स्वाहा। तरवे स्वाहा। गणाय स्वाहा। लोकपालाय स्वाहा। अलोकाय स्वाहा। महात्मने स्वाहा। सर्वपूजिताय स्वाहा। सकलाय स्वाहा। त्रिशकलाय स्वाहा। संपन्नाय स्वाहा। शुचिय स्वाहा। भूतनिषिताय स्वाहा। आश्रमस्थाय स्वाहा। कोपस्थाय स्वाहा। विश्वकर्मपत्ये स्वाहा। वराय स्वाहा। विशाल शाखाय स्वाहा। तमोपष्टाय स्वाहा। अनुजाश्रयाय स्वाहा। सुनिश्चलाय स्वाहा। कपिलाय स्वाहा। कपिकेशाय स्वाहा। आयुषे स्वाहा। परमात्मराय स्वाहा। गंधर्वाय स्वाहा। आदित्यवे स्वाहा। ताखियाय स्वाहा। शिवज्ञानाय स्वाहा। सुश्राहृदाय स्वाहा। परशुयारुदाय स्वाहा। देवाय स्वाहा। आर्तकारणे स्वाहा। सुभाषबांधाय स्वाहा। तंबीवीनाय स्वाहा। महाकोपालाय स्वाहा। उदर वीर से स्वाहा। जलीशाय स्वाहा। उगर वंशकराय स्वाहा। वशाय स्वाहा। वशनादाय स्वाहा। अन्य निधाताय स्वाहा। सर्वांग स्वरूपिणे स्वाहा। मायायुते स्वाहा। शोधाय स्वाहा। अनलाय स्वाहा। अन्नलाय स्वाहा। बंधनाय स्वाहा। बंधकृते स्वाहा। सुमद विनामोचनाय स्वाहा। संज्ञे ज्ञाने स्वाहा। सकार महाराय स्वाहा। महादुष्टोदित रिपवे स्वाहा। बुधाविदिताय स्वाहा। सुरवाय स्वाहा। शंकराय स्वाहा। शुभ्राय स्वाहा। अदनाय स्वाहा। अमरेशाय स्वाहा। महादेवाय स्वाहा। विष्णुरूपाय स्वाहा। सुरहारिदिने स्वाहा। अहम बुद्धानाय स्वाहा। अन्यलाभाय स्वाहा। चिकित्सानाय स्वाहा। हरिषे स्वाहा। अजय कपाधाय स्वाहा। कापालिन्ये स्वाहा। त्रिशंक कव्ये स्वाहा। ओम अजिताय हे स्वाहा। तुले महाराज तिसरे तिसरे शुक्लमसे सूत्रमसे धामासे यो युद्रा अग्नो यो अस्तो यो आशो दिशो या वनस्पतिषो यो। रुद्रा विश्वथा भवनाः विशेष तस्मै रुद्रा नमो अस्तु देवा। ओम शिवाय स्वाहा। तुलिबे पोषण हरस्ते सहस्रं कमलं बल्यादाय पदयो यदेको हुने तस्मै निज बुधर नेत्र कमलं गतो भक्ते द्रेक्या परिणतमसोच कृवपशा त्रयाणां रैख्याये त्रिपुरहर जाग्रेति जगतां कृतो सप्ते जाग्रतमसि फलयोगे कृतमतां कुकर्म प्रवस्तं फलति पुरुषाणां मन्वते अतः स्वां संवृते क्रतुषु फलदान प्रतिभवं शतोषधा बोध्वा दृढपरिकरः कर्म सुजना क्रियादैख्योदैख्या कृतपरिविधे तृणवृतां मुषीणामावेज शरणसरैषा सुरगणः क्रतो त्वत्ता कृतबलविधान विष्णुरो द्रवं कर्तो सदा विदुरमविचारः हे मुखा तुलिमर आहुति। दंतरे स्वाहा, धूमकृत्वे स्वाहा, स्कंदाये स्वाहा, विष्णुन पद्माये स्वाहा, दात्रे स्वाहा, शुक्राये स्वाहा, वैष्णवे स्वाहा, मित्राये स्वाहा, लुष्टे स्वाहा, ध्रुवाये स्वाहा, वश्ये स्वाहा, प्रभवाये स्वाहा, सर्वगाये स्वाहा, वाये स्वाहा, अर्मिणे स्वाहा, सवित्रे स्वाहा, रव्ये स्वाहा, उपगंगाये स्वाहा, विधात्रे स्वाहा, संध्यात्रे स्वाहा, भूत भावनाये स्वाहा, अतीत ख्याये स्वाहा, हराये स्वाहा, वामस्ये स्वाहा, सर्वकाम गुणावहाये स्वाहा, पदवाकाये स्वाहा, महाकावत्राये स्वाहा, चंद्रवक्त्राये स्वाहा, मनोरमाये स्वाहा, वल्लभत्ये स्वाहा, उपशांताये स्वाहा, पुराणाये स्वाहा, पुनर्चनिचे स्वाहा, कुरुकर्के स्वाहा, कुला वासिने स्वाहा, करो भूताये स्वाहा, गवो उपशादाये स्वाहा, सरुषाये स्वाहा, दर्भशान्ये स्वाहा, सर्व शाप्राण नापतये स्वाहा, देव देवाये स्वाहा, सुखासक्ताये स्वाहा, सद सत्य स्वाहा, सर्वरत्न विद्ये स्वाहा, कैलाश शिखर वासने स्वाहा, हिमवंत रश्मिश्याये स्वाहा, कुलहारने स्वाहा, कुलत्रिये स्वाहा, बुध विद्याये स्वाहा, बोह प्रजाये स्वाहा, वाणिन्याये स्वाहा, वरदकिन्ये स्वाहा, वृक्षाये स्वाहा, बल्लाय बुकलाये स्वाहा, चंदन छंदाये स्वाहा, सुमन ग्रीवाये स्वाहा, महाजेत्रिवे स्वाहा, ओलोलाये स्वाहा, मोह वशीये स्वाहा, सिद्धार्थ कारणे स्वाहा, सिद्धार्थाये स्वाहा, छंदो वेकार कर्णात गाये स्वाहा, समानादाये स्वाहा, समवष्टाये स्वाहा, समागाये स्वाहा, सुबानाये स्वाहा, प्रभुवात्समने स्वाहा, जागृत कलाये स्वाहा, तालिने स्वाहा, लोकसुताये स्वाहा, तरिवे स्वाहा, सागराचे स्वाहा, नवचक्रग्राम है स्वाहा, कुतो मालिने स्वाहा, स्वाहा वनाये स्वाहा, भूतलयाये स्वाहा, भूतपत्ये स्वाहा, अहोरा त्रय निंदनाये स्वाहा, सर्वभूतनाद वाहित्रे स्वाहा, सर्वभूत नाह लिवाये स्वाहा, कौरभवे स्वाहा, भवाये स्वाहा, उमुदाये स्वाहा, सुनीताये सा, अश्वाये सा, भोजनाये सा, ओम प्राणधाराणाय सा, ओम धृतिमध्ये सा, ओम मते मते सा, ओम दक्षाये सा, सुकृताये सा, युगदीपाये सा, योगलाये सा, गोपतये सा, ग्रामाये सा, गोचरवासनाये स्वाहा। हरे हरिये स्वाहा, हरण भाव्यै स्वाहा। तुले मला तिजुसे शुक्लमसे रुद्रमसे नामसे प्रिय देवतानां देवता विग्रहणामि। ओम यो रुद्र अग्नो यो अप्सो यो औषधीशो या यो वनस्पतेशो यो रुद्रो विश्वा बहुना विशेष तमसे रुद्राय नमो अस्तु देवा। ओम गुहापालाय हे स्वाहा। तुले मारा वन पतिम हथ लास्टुक ललवित परुन। भवाशर्वो रुधिरा पशुपति रथोग्रस महा सता भीमे शाना विदित्य विधानष्टकमिदम् अमुष्मन् प्रेथेक्य प्रवचरतु देवो श्रुतिरपे प्रियायास्मै ताम्ने प्रणहित नमस्तो बहुते वपुष्प्रादुर्भावा अनमिदमिदं जन मणिपुरा पुरारीनै वाहं क्वचदपि भवन्तः प्रणतुम नमन्मुक्ता सम्प्रेतम् अग्रे प्रणतुम महेशेख्यं तैव्यं तत्यदमपराध द्वयमपि महेशेख्यं तैव्यं तत्यदमपराध द्वयमपि। मल्लयुज बेलपुत्र नमो नेदिष्टाये प्रयदौ देवेष्टा यत् नमो नमो चोदिष्टाये सुमृहर महेष्टाय च नमो नमो वर्षेष्ठाये त्रणयन विदेष्टाय च नमो नमो सर्वस्मैते तत्यदमिति सर्वाय च नमो बलऋषो भवाय नमो नमः प्रबलतं से तं संहारे हराय नमो नमः जनसकृते सतो धृतो प्रदाय नमो नमः बृहस्पते निस्तर गुणे शिवाय नमो नमः शंकराय नमो नमः सदाशिवाय नमो नमः श्रीपुष्पदन्त मुखगतेन स्तोत्रेण किं शरेण प्रियेण कुण्ठस्पतेन भर्तेन समाहितेन सोप्रेणितो भौतिमोतिमयी जयते वाग्मी पूजा श्रीमत् शंकर पाद्यो अर्पिता तेन मे देव प्रीतां ते सदा शिव तुल्यमर आहुत्यन सर्वपाश सुवर्तायै स्वाहा तख्याय स्वाहा धर्मसाधनाय स्वाहा अचलाय स्वाहा चराचरमन्ये स्वाहा सूक्ष्माय स्वाहा अमृताय स्वाहा गोवर्षे वराय स्वाहा साधुवर्षे स्वाहा कृष्याय स्वाहा आदिताय स्वाहा व्यवस्थवते स्वाहा सावित्रे स्वाहा अमृताय स्वाहा वयसाय स्वाहा सर्वसौख्यपाय स्वाहा सर्वसमस्ताराय स्वाहा पर्याय स्वाहा अनराय स्वाहा रतिभ्या स्वाहा सर्वसत्साराय स्वाहा सामभ्या स्वाहा पचाभ्या स्वाहा स्वयं समापानाय स्वाहा कलाभ्या स्वाहा कंठाभ्या स्वाहा लयभ्या स्वाहा मातृभ्या स्वाहा मूर्ताय स्वाहा अहं स्वाहा स्वाहा क्षणमुदाय स्वाहा खेनाभ्या स्वाहा विश्वक्षेत्राय स्वाहा प्रजाबीजाय स्वाहा लंकाय स्वाहा आदाय स्वाहा निर्माय स्वाहा सत्य स्वाहा असत्य स्वाहा व्यक्ताय स्वाहा व्यक्ताय स्वाहा प्रेत्रे स्वाहा मात्रे स्वाहा पितामहाय स्वाहा स्वर्गदाराय स्वाहा प्रजाधाराय स्वाहा मोकदाराय स्वाहा त्रिविष्टपाय स्वाहा निर्वाणाय स्वाहा साधनाय स्वाहा ब्रह्मलोकाय स्वाहा परागत्य स्वाहा देवासुर वन मात्रे स्वाहा देवासुर परायणाय स्वाहा देवासुर गर्वे स्वाहा देवाय स्वाहा देवासुर मुस्कृताय स्वाहा देवासुर महामात्राय स्वाहा देवासुर महाश्रियाय स्वाहा देवासुर महायख्याय स्वाहा देवासुर गण गृह्य स्वाहा देवताय देवताय स्वाहा देव शरण्य स्वाहा देवासुर पूजताय स्वाहा देवासुर श्रवाय स्वाहा विष्णुस्मे स्वाहा देवासुरमयी श्वराय स्वाहा देव सर्वदेवमयाय स्वाहा अष्टाय स्वाहा देवमन्ये स्वाहा अर्थ साधकाय स्वाहा उद्दिते स्वाहा त्रिवरकरामाय स्वाहा वेदाय स्वाहा वृजस्य स्वाहा विजसोबराय स्वाहा हिताय स्वाहा हस्तशुराय स्वाहा व्याकृताय स्वाहा देवसिंहाय स्वाहा नर शर्भाय स्वाहा विबोधाग्रचर श्रेष्ठाय स्वाहा सर्व देवतात्मोत्तमाय स्वाहा ग्रहग्राहकादाय स्वाहा अति निसर्गाय स्वाहा सुनान नाग स्वरूपनाय स्वाहा शृंगने स्वाहा शृंग प्रियाय स्वाहा। वृषभे स्वाहा राजा राजत्र पूजिताय स्वाहा अभिरामाय स्वाहा सुरगणाति रामाय स्वाहा सर्वसाधनाय स्वाहा ललाट अख्याय स्वाहा विषयदेवाय स्वाहा सर्वभम विचारतस्यै स्वाहा सवास राणपदीय स्वाहा नेत्रे निद्राय वर्णाय स्वाहा सिद्धार्थ स्वाहा सर्वभूतार्थ स्वाहा निमृत समस्ताय स्वाहा ओम व्रतदेवे सा परम ब्रह्मे सा भक्तानां परमागत्ये सा शांतदीप तेजस्मसे सा श्रीमते सा श्रीवर्धनाय स्वाहा। तिरुसे शुक्लमस्य सूत्रमस्य नामस्य प्रयो देवतानां देवतेभ्यो गृह्णामि। यो रुद्रा अग्नो यो अप्सो यो ओषधीशो यो वनस्पतिशो यो रुद्रो विश्वा भवना विवेश तस्मै रुद्राय नमो अस्तु देवा। ओम जगतै स्वाहा। तुले मारा पोषण पोषण त्रय महाराज नागेंद्र हाराय त्रिलोचनाय भस्माधराधाय महेश्वराय देवाय देवाय दिगंबराय तस्मै नकाराय नमः शिवाय। मातंग चर्माभरभूषणाय समस्त गिरवान नाचताय त्रैलोक्यनाथाय पुरातकाय तस्मै मकाराय नमः शिवाय। शिवामुखम्बोज विकासनाय नकेश यज्ञेश विनाशकाय चंद्राकवैशा नरलोचनाय तस्मै शिकाराय नमः शिवाय। वशिष्ठ कुंभो भवगौतमादय मुनि त्रिवेद्या गिरीश्वराय शिवनीलकंठाय वृषस्वजाय तस्मै वृकाराय नमः शिवाय। यज्ञ स्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय नित्याय श्रद्धाय निरंजनाय तस्मै यकाराय नमः शिवाय। तुले मारा बे पोषण पोषण नमामि शमशान निर्वाण रूपं विभं वेपकं ब्रह्म वेद स्वरूपम् अजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहं निराकारमोकारमूलं तुरीयं गिराज्ञानगोतेतमीशं गिरीशं करालं महाकाल कालं कृपालं गुणागार संसारवारं नतोऽहम्। तुषारादिशङ्का सुघोरं गम्भीरं मनोभूतकोटे प्रभासु शरीरं सुब्रह्मलोकल्पलोलीन चारुगङ्गा लतस्ते बालबोधेन कण्ठे भुजङ्गौ चलत्कुण्डलं भूसुनेन्द्रे विशालं प्रसन्नं नीलकण्ठं दयालं मृगाधीश चर्माभरं मुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि। प्रचण्डं प्रकण्डं प्रबलं परेशम् अखण्डम् अजं बाणकोटे प्रकाशम् त्रियाशूल निर्मूल शूलन पाने भजेऽहं भवानी पते भजेऽहं भवानी पते भावगम्यम्। कलातीत कल्याण कल्पातकारी सवा सज्जनानंदन ताता पुरारी चिदानंद चिदानंद संदो मोहे पकारी प्रसीद प्रसीद प्रभु मनधारी। न यावत् मानात् पदारविन्दं भजे तीतलोके परे वा नारायण न तावत् सुखं शान्ति सुधापाशनं प्रसीद प्रभो सर्वभूताङ्गवासं। न जानामि योगं जपं नैव पूजा ततोऽहं सदा सर्वदा शुभं त्वदीयं जरा जन्म दोखो घातुम बाणं प्रभो पाहि शाप्तापनाशीम शम्भो। दुराष्टक्यं प्रयोक्त प्रवेश विवेशन हरे तोष्ये हे ये पठेतु नरा भक्तां तेषां शंभु सीदयते। तुले मारा पूर्णा पुनः तिजु से अमि वक्त जटाधारी ते आसनी बेस सारी अग्निवतन बच्चे त्रावन अथ मज तो तुलन अथ मज त्रावन मुश्क फल्यान अत। ओम यो पुनः से क्रमसे सूत्रमसे धामासे ओम रुद्रो अग्नो यो अस्तु भू औषधे यो वनस्पते यो रुद्र विश्वा। पुनः सारी रटो फल्या फल्या अक्षत यम तह सारी छो तम रटो सारी अनस फल्या फल्या। ओम यो रुद्र अग्नो अस्तो वे अशोधीनाथ वनस्पते यो रुद्र विश्वा भवनो विशेष तस्मै रुद्राय नमो असु देवा। ओम जगत्यहि स्वाहा। भगवती करना वरुत सारने शंकर साकार सपदो तो दियो तर्पण पुन रटो मीन अत पे पान। अनेक शिव सहस्त्र नाम सहस्र स्वाहाकारा होमे भगवान भवाय दिवा सर्वाय दिवा रुद्राय दिवा पशुपति दिवाय उग्राय दिवाय भीमाय दिवाय महादिवाय ईशान दिवाय ईश्वर दिवाय उमा सहित शिवा पार्वती सहित परमेश्वराय प्रीता तो प्रीता संतो पुनः शनो देवी अत पे फिर वापस में पुनः शनो देवी श्रवणा पुनः शनि देवी श्रवणा पुनः शनि देवी श्रवणता दिव सारी लवेना। जय हिंद। प्रजानाथं नाथ प्रसभं भिकांसं द्वैतरां गतं रोहित भूत्वा विषमिषांसेत्यवपुष धनुष्पाण्यर्यार्थं दिवम् अपि सपत्रा कृत मम त्रिसन्त्यं ते द्यापेत्रजित्रन् भृगेन्द्याधर्बसा अपूर्वं लावण्यविभूषण तनोस्ते विमुषतां मुनीनां दाराणां समजन सकोपे वितिकरा यतो भग्ने गोहे सकृत अपि सपर्या विदधतां द्रवमोक्षशलीलं किमपि पुरुषारात् प्रसवते स्वलात् वैल्या शंशाद्रत धनुष्मय हायित्रन्वत् पुरा पुष्टं तुष्ट्वा पुरमथन पुष्पा यदमपे यदेत्रैनं देवे यमुनिरत दे हाय घटना दवैते ता वेदावत वरद मुग्धा युतया तुले मारा आहुति वन। ओम प्रवेशनात्रात्रयी स्वाहा प्रकृताय स्वाहा महर्षिणे स्वाहा जितकामाय स्वाहा जितेन्द्राय स्वाहा गंगाधाराय स्वाहा सुवासे स्वाहा तपसे स्वाहा कर्मतस्य तये स्वाहा नराय स्वाहा माघृताय स्वाहा मा नित्याय स्वाहा अप्सरो गण सेवताय स्वाहा महाकवितये स्वाहा दुर्निवेशय स्वाहा दातवे स्वाहा नेक स्वाहा नुचराय स्वाहा चलाय स्वाहा अवेदनीयाय स्वाहा आदेशाय स्वाहा सर्व गंध सुख वहाय स्वाहा तोरणाय स्वाहा तारणाय स्वाहा वाताय स्वाहा परिधिपते स्वाहा खेचराय स्वाहा संयोग वरदान्य स्वाहा वरदाय स्वाहा महावृद्धाय स्वाहा गणाधिपाय स्वाहा नित्य धर्म सहायाय स्वाहा देवासुरपत्य स्वाहा रतिये स्वाहा युक्ताय स्वाहा युक्त भाव्य स्वाहा त्रिदशाय स्वाहा सुप्रसन्नाय स्वाहा आषाढ़ाय स्वाहा सुषाढ़ाय स्वाहा द्रव्याय स्वाहा हरणाय स्वाहा हार्य स्वाहा विपुषे स्वाहा वर्ततानाय स्वाहा नित्याय स्वाहा विशिष्टाय स्वाहा मारताय स्वाहा शिरोहारणे स्वाहा विमृतने स्वाहा सर्वलक्षण लखिताय स्वाहा अखराय स्वाहा खराय स्वाहा योगिने स्वाहा सर्वयोगिने स्वाहा महाबलाय स्वाहा सुभस्नाय स्वाहा असमानाय स्वाहा तीर्थदेवाय स्वाहा मातृत्य स्वाहा निजमाय स्वाहा जीवनाय स्वाहा मंत्राय स्वाहा अनिनिताय स्वाहा बोकर्षाय स्वाहा रुद्र प्रभूताय स्वाहा रक्तागाय स्वाहा महावरुण निंदाभूत्य स्वाहा मूलाय स्वाहा विशालाय स्वाहा अमृताय स्वाहा व्यक्ति व्यक्ताय स्वाहा तपोनिधिय स्वाहा आरोहणाय स्वाहा अधिरोहाय स्वाहा शील धारिणे स्वाहा मा तपसे। कल्पाय स्वाहा, सेना कल्पाय स्वाहा, महाकल्पाय स्वाहा, योगाय स्वाहा, योगकराय स्वाहा, गतिय स्वाहा, योग रूपाय स्वाहा, मारूपाय स्वाहा, पवनाय स्वाहा, गणाय स्वाहा, अवधाय स्वाहा, न्याय निर्वापनाय स्वाहा, पादाय स्वाहा, पड़ताय स्वाहा, अचलोपमाय स्वाहा, बोमालाय स्वाहा, महामालाय स्वाहा, मासुमालाय स्वाहा, बोलाचनाय स्वाहा, विस्ताराय स्वाहा, लवनाय स्वाहा, कूर्याय स्वाहा, कुसुमाय स्वाहा, ओम सुफल लोधाय स्वाहा। शुक्लमसे रुद्रमसे धामसे प्रियो देवतानां देवता यो गृह्णामि देवस्ता यो गृह्णामि। ओम यो रुद्रा अग्नो यो अप्सो यो अशो दिशो यो वनस्पतेशो यो रुद्रा विश्वा भुवना विश्वेश तस्मै रुद्राय नमो अस्तु देवा। ओम विश्वाव्यै स्वाहा। तुले पद्म श्मशानीशा क्रीडा सुमृहरिपिशाच सहचरा चिता भस्मालीपा शृङ्गति नकुरोटे परिकरा अमङ्गल्यं शीलं तव भवत् नामैव अखिलं तथापि स्मृतेन वरद परम मङ्गलमसे मना प्रेत्यक चेते सविदं विधायात मूर्ता प्रदेश करो मान प्रमद सलिलो दृशा यदा लोक्यं लादं हृदय विनिमयामृतमये दतस्मिन् तं किं किमपि यमुनस्त किल भवान् तवैकस्तं सोम त्वमसि पवनस्तं हत्वः तमात्मानं व्योम तं धरन् आत्मा त्वमिति च परेच्छेतमेव त्वं परिणात विवृगिरम् न व्यध्वस्तं वयमित्यस्ति बहुसे त्रये त्रस्तो वर्ते त्रिभुवनमथो अपि सुरा अकारा च वर्ण रचिदते विकृते तुरीयं ते नाम मुनिभे समस्तं व्यस्तं तं शरणदगुणा। ओम इति पदं तुलिमर आहुत्यं। वृषभंगाय स्वाहा, मुनिवृद्धाय स्वाहा, जटाधाराय स्वाहा, इंद्राय स्वाहा, विसर्गराय स्वाहा, सुमुखाय स्वाहा, शराय स्वाहा, सर्वयुगाय स्वाहा, महासे स्वाहा, निवेदाय स्वाहा, सुंदवंदे स्वाहा, सुगम दंडाय स्वाहा, माधुनिषे स्वाहा, गंधमालिने स्वाहा, भगवते स्वाहा, सर्वकर्मणामृतताय स्वाहा, मंथाय स्वाहा, बोलाय स्वाहा, भावे स्वाहा, सकलाय स्वाहा, सर्वलोक्षणाय स्वाहा, नाराय स्वाहा, तालाय स्वाहा, करस्तोलिने स्वाहा, अरुष हंस समनाय स्वाहा, वहाय स्वाहा, मित्रपत्य स्वाहा, सुव्याख्याताय स्वाहा, लोकाय स्वाहा, सर्वशरणाय स्वाहा, क्रमाय स्वाहा, मुंडाय स्वाहा, निर्वापाय स्वाहा, व्यक्तताय सा, दंडिने सा, कुंडने सा, विष्कर्णाय सा, हरदख्याय सा, कुंभाय सा, वृजने सा, शक्तिजहाय सा, सहस्रपादे सा, सहस्रमूर्ध्ने सा, देवनिंद्राय सा, सर्वभूतमयाय सा, गौरवे सा, सहस्रभाव्य सा, सर्वज्ञंगाय सा, शरणाय सा, सर्वलोककृत्य सा, ओम विपाशाय सा, महद्दिवे सा, मंत्राय सा, कठिनाय सा, कृष्ण पिंगलाय सा, ब्रह्म दंड विमोच मात्रे सा, सप्तान्वेषताप सा, भूतिय सा, पद्म गर्भाय सा, महागर्भाय सा, ब्रह्म गर्भाय सा, जलोध्रुवाय सा, गर्भन्ये सा, ब्रह्मकृत्य सा, ब्रह्मणे सा, ब्रह्मवेदे सा, ब्रह्मणाय सा, गतिये सा, अनंत रूपाय सा, अनेकल महात्मे सा, ओम विश्वा शिवे स्वाहा। ओम आत्मसमभावाय स्वाहा, ऊर्ध्वगतिमे स्वाहा, पुष्पत्य स्वाहा, वातरस्य स्वाहा, मनोजवाय स्वाहा, चंदनाय स्वाहा, भगमालाग्र्याय स्वाहा, अग्नव्याय स्वाहा, अनंतर्गाय स्वाहा, अनंतराय स्वाहा, किरण कार महा। त्रैविन्ये स्वा नीलमौल्ये स्वा पिनाकृते सा उमापते सा उमाकांताये सा जहानिवीर भूते सा अनबराये सा भर्राये सा भरहाये सा वर्धाये सा वीरशाये सा समहासतनाये सा महाप्रसादाये सा दमनाये सा श्रोत्रिणे सा श्वेत पिंगलाये सा प्रीतामन्ये सा परमात्मने सा ओम प्रीतामन्यै स्वाहा। तिदुसे शुक्लमसे रुद्रमसे दामसे प्रिय देवतानां देवता गृह्णामि यो रुद्रा अग्नो यो अस्तु यो अशो दिशो यो तस्मिन् शो यो रुद्रो विश्वा भवना विवेशतमे रुद्राय नमो अस्तु देवा ओम प्रधान बृहत्यै स्वाहा।